ओम ह्रीं क्लीं ह्रीं श्रीं दुर्गायै नमः। ओम जटाजुषसमयुक्तां मण्डन्दुगीतशेखरां रोचनत्वे संयुक्तां पुण्यसिन्धुसदृशां तप्तकञ्चनवर्णभ्यां सुप्रतिष्ठां सुरोचनां नवयौवनसम्पन्नां शरमाभरणभूषितां सुचारुदशनां देवीं विनह्नतपयोधरां श्रीभङ्गसंस्मारं महिषासुरमर्दिनीं हीनालयदशनिष्पर्शदशमाहूषमण्डितं त्रिशूलेदखिलधेयं खड्गं चक्रं क्रमादधः तीक्ष्णबाणा तथा शक्ति दक्षिणे सन्निवेशेत कीर्तनपूर्णचापञ्च भाषमङ्कुलीवचः घण्टाङ्गमनसुवापि वामतः सन्निवेशेत अधस्तामयिजं तत्शिरश्च प्रदर्शयेत क्षीरशिरकं तत्तालवं खड्गपाणिं त्रिशूलेन निर्भिन्नं निर्जदन्तविभक्षितं रक्तारतिविदाङ्गस्य रक्तविस्फुरीरेक्षणं वस्तिनं रघुवासन भ्रूकुटीविशरणं शपाश वामहस्तेन ईशकदञ्जदुर्गया मम दुर्विवर्तञ्च देवसिंह प्रदर्शयेत देवास्तदक्षिणवादं समं सिंहपरिस्थितिं किञ्चिदुर्धन्तभावामङ्गष्टमहिषोपरि शत्रुकैकर्मदेवी दत्तदानपदर्पहां प्रसन्नपदमं देवी सर्वकामफलप्रदां स्त्रियमानं च तद्रूपममरे सन्निवेशेत उग्रचण्डा प्रचण्डा च चण्डप्रचण्डनायिका चण्डा चण्डपती दैवः चण्डरूपदी चण्डिका अस्ताभिः शक्तिभिष्टाभिः सततं परिवेष्टेत चिन्तये जगताङ्गधात्री धर्मकामार्थमक्षताम् ॐ ऐं ह्रीं श्रीं दुर्गायै नमः। ॐ जयन्ती मङ्गलाकाली भद्रकाली कपालिनी